दशमस्कन्धः अथ चतुरशीतितमोऽध्यायः 84th chapter रागं हिन्दोळं श्रीशुक उवाच श्रुत्वा प्रीता सुबलपुत्यतयाज्ञसेनी माधव्यतक्षितिपपत्य उत स्वगोप्यः कृष्णे किलात्मनिहरौ प्रणयानुबन्धम् सर्वाविसिस्पिरुलम् अश्रुकलाकुलाक्ष्यः इति सम्भाषणमानासु स्त्रीभिः स्त्रीषोर्वृषु आययुर्मुनयस्तत्र कृष्णरामदिदीक्षया द्वैपायनो नारदश्च च्यवनो देवलोसितः विश्वामित्रश्चानन्दो भरद्वाजोत गौतमः रामस्य शिष्यो भगवान् वसिष्ठो गालवो भृगुः पुलस्त्य कश्यपोत्रिश्च मार्कण्डेयो बृहस्पतिः द्वितः तितश्च द्वितस्त्री ततश्चैकतश्च ब्रह्मपुत्राः तदा गिरः अगस्त्यो याज्ञवल्क्यश्च वामदेवादयो परे तान् दृष्ट्वा सकसौत्थाय प्रागासीनान् पादयः पाण्डवा कृष्णरामो च प्रणेमुर्विश्ववन्दितान् तान् अनर्जुल्यता सर्वे सह रामोचितोर्चयत् स्वागतासनपादार्घ्यमाल्यधूपानुलेपनैः उवाच सुखमासीनान् भगवान् धर्मगुप्तनुः सदसस्तस्य मगतो यतवाचो न शृण्वदः श्रीभगवानुवाच अहो वयं जन्ममृतो लब्धं कास्येन तत्फलं देवानामपि दुष्प्रापं यद्योगेश्वर दर्शनं किं स्वल्पतपसां नृणाम् आचार्यां देवचक्षुषां दर्शनस्पर्श प्रश्न प्रह्वपादार्चनादिकं न ह्यमयानि तीर्थानि देवानुचिनामयः ते पुनन्त्युरुकालेन दर्शनादेव साधवः नाग्निर्न सूर्यो न च चन्द्रतारकाः न भूर्जलं कं श्वसनोतु वाङ्मनः उपासिता भेदकृतो हरन्त्यगं विपश्चितो गृह्णन्ति मुहूर्तसेवया यस्यात्मबुद्धिः कुणपे त्रिदादुके स्वदीकलत्रादिषु भौम इज्यदीगे यत्तीर्थबुद्धिः सलिलेन करिचित् जनेषु अभिज्ञेषु स एव गोचरः श्रीशुक उवाच निशम्येतं भगवतः कृष्णस्य कुण्ठमेधसः वचो दुरन्वयं विप्राः तुष्टिमासन्द्रमद्यः शिरं विमृश्य मुनय ईश्वरस्येषितव्यतां जनसङ्ग्रह इत्यूचुः स्मयन्तस्तं जगद्गुरुं मुनय ऊचुः यन्माया तत्त्वविदुत्तमा वयं विमोहिता विश्वसृजामधीश्वराः यदि ईशितव्या यदि गूढ ईहया अहो विचित्रं भगवद्विचेष्टितम् अनीहये तद्बहुदैक आत्मना सत्यवत्यदिबन्धबध्यते यदा भौमैर्हि भूमिर्बहुनामरूपिणी अहो विभूम्नः चरितं विडम्बनम् अथापि काले स्वजनाभिमुक्तये विवर्षि सत्त्वं कलनिग्रहाय च स्वलीलया वेदपदं सनातनं वर्णाश्रमात्मा पुरुषः परो भवान् ब्रह्मदे हृदयं शुक्लं तपस्वाध्याय संयमैः यत्रोपलब्धं सद्व्यक्तम् अव्यक्तं च ततः परं तस्मात् ब्रह्मकुलं ब्रह्मण्ये शास्त्रयोनिस्तु अमात्मनः सभाजयसि सद्धाम तद्भ्रा ब्रह्मण्याग्रणीर्भवान् अद्य नो जन्म साफल्यं विद्यायाः तपसोदृशः त्वया सङ्गम्य सत्कृत्या यदन्तश्रेयसां परः नमस्ते भगवते कृष्णाय कुण्ठमेधसे स्वयोगमाया छन्नमहिम्ने परमात्मने नयं विदन्त्यमि भूपा एका रामाश्च वृष्टयः माया जवनिका छन्नमात्मानं कालमीश्वरं यथा आश्रयान् पुरुष आत्मानं गुणतत्पदृक् नाम मातेन्द्रियाबाधं न वेदरहितं परम् एवं त्वा नाम मात्रेषु विषयेषु इन्द्रिये हया मायया विभ्रमच्चित्तो न वेदस्मृत्युपप्लवात् तस्याद्यते तदृशिमङ्घ्रिमघौ कमर्षातीर्थास्पदं हृदि कृतं स्वीपक्वयोगैः उत्सिक्तभक्त्युपहताशय जीवकोशा आपुर्भवद्गतिमथोऽनुगृहान भक्तान् श्रीशुकोवाच इत्यनुज्ञाप्य दाशारं धृतराष्ट्रं युधिष्ठिरं राजश्चे स्वश्रमान् गन्तुं मुनयो दधिरे मनः तद्वीक्ष्यदानुभव्य वसुदेवो महायशाः प्रणम्य च उपसङ्गृह्य बभाषेदं सुयन्त्रितः वसुदेवोवाच नमो वः सर्वदेवेभ्यः ऋषयः श्रोतुमर्हत कर्मणा कर्मनिर्हारो यथास्यान्नस्तदुच्यताम् नारद उवाच नातिचित्रमिदं विप्रा वसुदेवो बुभुत्सया कृष्णं मत्वार्भकं यन्नः पृच्छति श्रेयात्मनः सन्निकर्षो हि मर्त्यानाम् अनादरणकारणम्
गाङ्गं हित्वा यथान्यापः तत्रत्यो याति शुद्धये यस्य अनुभूतिः कालेन लयोत्पत्त्यादिनास्य वे स्वतोऽन्यस्माच्च गणतः न कुतश्च न शिष्यति तं क्लेश कर्म परिपाक गुणप्रवाहैः अव्याहतानुभवमीश्वरम् अद्वितीयम् प्राणादिविश्वविभवैः उपगूढमन्यो मन्येत सूर्यमिव मेघहिमोपरागैः अतो शुर्मणयो राजन्नाभाष्यानकदुन्दुभिम् सर्वेषां शृण्वतां राज्ञा तथैव अच्युतनामयो कर्मणा कर्मनिर्हारं येष साधु निरूपितः यश्रद्धया यजेद्विष्टुं सर्वयज्ञेश्वरं मकैः चित्तस्योपशमोऽयं वै कविभिः शास्त्रचक्षुषा दर्शितस्तुगमो योगो धर्मश्चात्ममुदावकः अयं सुस्तेनः पन्था द्विजातिर्गृहमेदिनः यच्छ्रद्धयाप्तवित्तेन शुक्लेन युज्येत पूरुषः वित्तेषणां यज्ञदानैः गृहैर्दारैः सुतेषणाम् आत्मलोकेशना देवकालेन विसृजेत् बुधः ग्रामे त्यक्तेषणा सर्वे युर्धीरास्तपोवनं ऋणैः त्रिभिर्द्विजो यातो जातो देवर्षि पितॄणां प्रभो यज्ञाध्ययनम् अध्ययनः पुत्रैः तान्यनिस्तीर्य त्यजन् पतेत् त्वं तु अद्य मुक्तो द्वाभ्यां वै ऋषिपुत्रोर्महामते यज्ञैः देवर्णमुन्मिच्य नृणो शरणो भव वसुदेव भवानूनं भक्त्या परमया हरिं जगतामीश्वरं प्रार्थः स यद्वां पुत्रतां गतः श्रीशुकोवाच इति तत्वचनं श्रुत्वा वसुदेवो महामनाः तान् ऋषीन्द्विजो वव्रे मूर्ध्रानम्य प्रसाद्य च तयेनं ऋषयो राजन् विदा धर्मेण धार्मिकम् तस्मिन् अयाजयन् क्षेत्रे मकैः उत्तमकल्पकैः तद्दीक्षायां प्रवृत्तायां श्रेयः पुष्करस्रजः ताता सुवासो राजन् राजानः सुष्फलङ्कृताः तन्महिष्यश्च मुदिता निष्ककण्ठ्यः सुवासः दीक्षाशालामुपाजग् बहुवालिप्ता वस्तुपालयः नेदुर्मृदङ्गपटः शङ्खभैर्यानकादयः नटुर्तुर्नटनर्तक्यः दुष्टुः सूतमागताः जगुः सुकण्ठ्यो गन्धर्व्यः सङ्गीतं सहमर्त्रिकाः तम् अभ्यसिञ्चन् विधिवक्तम् अव्यवक्तं ऋत्विजः पत्नीभिः अष्टादशभिः सोमराजविवोडुभिः ताभिर्दुकूलवलयैः नारणोपुरकुण्डलैः स्वलङ्कृताभिः विभवो दीक्षितो अजिनसंवृतः तस्य ऋत्विजो महाराज रक्तकौशेयवासः ससदस्या विरेजुस्ते यथा वृत्रहनोद्वरे तदा रामश्च कृष्णश्च स्वै स्वै बन्धुभिरन्वितौ रेजतु स्वसुतैर्दारैः जीवेषु स्वविभूतिभिः ईजेनु यज्ञं विधिना अग्निहोत्रादिलक्षणैः प्राकृतैर्वैकृतैर्यज्ञैः द्रव्यज्ञानक्रियेश्वरम् अतऋत्विभ्यो ददात्काले तान्नातं सदक्षिणाः स्वलङ्कृतेभ्योऽलङ्कृत्य गोभू कन्या महाधनाः पत्ये संयाजावृत्यैः चरित्वा ते महर्षयः सस्तूहा रामः हृदे विप्राजमानः पुरःसराः सातोऽलङ्कार वासांसि वन्दिभ्योदा तथा स्त्रियः तदस्वलङ्कृते स्वलङ्कृतो वर्णाश्वाश्वभ्यो अन्नेन पूजयत् बन्धून् सदारान् ससुदान् पारिवर्गेण भूयसा विदर्भ कोसल कुरून् काशिकेकय सञ्जयान् सदसि ऋत्विक्सुरगणान् नृभूत पितृचारणान् श्रीनिकेत मनुज्ञाप्य शंसन्तः प्रयुक्तुम् धृतराष्ट्रोऽनुजः पार्थ भीष्मपुत्रोऽनुहृतायमो नारदो भगवान् व्यासः सुहृत् सम्बन्धि बान्धवाः बन्धून् परिष्पज्येदून् सौहृदात् क्लीन्न चेतसः ययुर्विरह कृच्छेन स्वदेशाश्चापरे जनाः नन्दस्तु सख गोपालैः प्रकृत्या पूजयार्चितः कृष्णरामोग्रसेनाद्यैः निवासीत् बन्धुवत्सलः वसुदेवः अञ्जसोत्तीर्य मनोरथमहार्णवम् सुहृद्विदप्रीतमनानन्दमाह करे स्पृशन् वसुदेव उवाच भ्रातरीश कृतः पाशो नृणाम्य स्नेहसङ्गितः तं दुस्तिजमहं मन्ये शूराणामपि योगिनाम् अस्मा स्वप्रतिकल्पेयं यत्कृताज्ञेषु सत्तमैः मैत्यर्पिता बलावापि न निवर्तेत करिहिचित् प्रागकल्पा च कुशलं भ्रातर्वो नाचरामहे अधुना श्रीमदान्दाक्षानं श्यामः पुरःसदः आराज्य श्रीरभूत् पुंसः श्रेयस्कामस्य मानद स्वजनानुद बन्धून् न पश्यति यदा श्रीशुकोवाच एवं सौहृदशातिल्य चित्त आनकदुन्दुभिः रुरोध तत्कृता मैत्रीं स्मरन् अश्रुविलोचनः
नन्दस्तु सख्युः प्रकृते प्रेम्णा गोविन्द रामयोगो अद्यश्व इति भासान्त्रेण यदुभिर्मानितो अवसत् ततः कामे पूर्यमानः सव्रजः सह बान्धवः प्राज्ञाभरणक्षौम नानार्घ्यपरिच्छुदैः वसुदेवः उग्रसेनाभ्यां कृष्ण उद्धव बलादिभिः दत्तमादाय पारिवर्गं यापितो यदुभिर्ययो नन्दो गोपाश्च गोप्यश्च गोविन्द शरणाम्बुजे मनक्षिप्तं पुनरर्तुं मनीषा मधुराम्ययुः मन्दुषु प्रतियादेषु वृष्टय कृष्टदेवताः तीक्ष्य प्रावृशमासन्नामियुर्द्वारवतीं पुनः जनेभ्यः कथया चक्रुः यदुदेव महोत्सवं यदासी तीर्थयात्रायां सुहृत् सन्दर्शनादिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे तीर्थयात्रानुवर्णनं नाम चतुरशीतितमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।